सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। ॐ जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि। ॐ या श्री स्वयं सुकृतिना भवनेष्वलक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धिं श्रद्धाशतां कुलजनप्रभवेषु लज्जा तां त्वं नतास्म परिपालय देवि विश्वम्। ॐ कालाभ्राभं कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्दादिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेत दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामे। ॐ ऋषिर्वाच शक्रादयः सुरगणा नेतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टवो प्रणतिनम्रशिरोधरांसा वाग्भिः प्रहर्षपुलगोद्गमचारुदेहा देव्या यया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तां वामिकामखिलदेवमहर्षिपूज्यां भक्त्या नतास्म विदधातु शुभानि सानः। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्मा हरश्च नहि वक्तुमलं बलं च चाचण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभयस्य मतिं करोति। या श्री स्वयं सुकृतिना भवनेष्वलक्ष्मी पापात्मनां कृतधियां हृदये सुबुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवि विश्वम्। किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यं सुरक्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु। हेतुः समस्तजगतां त्रिगुणापि दोषैर्न ज्ञायसे हरिहराधिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंसभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या। यस्या समस्तसुरता समुदीरिणेन तृप्तिं प्रयातु सकले सुमुखेषु देवी स्वाहा शिवे पितृगणस्य च तृप्तिहेतु उच्चार्यसे त्वं देव जनेश्वरा च। या मुक्तहेतुरविचिन्त्य महाव्रता त्वं व्यभ्यस्यसे सुनियतेन्द्रियतत्त्वसारे मोक्षार्तिभिर्मुनिविरस्तसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी। शब्दात्मिका सुविलर्घ्यजुषां निधान मोद्गीतरम्यपदपाठवतां च शाम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री। मेधासि देवि विदिताखिल शास्त्रसारा दुर्गासि दुर्गभवसागर नौरशङ्का श्रीकैटभारि हृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा। ईशप्तहालममलं परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्युद्भुतं प्रहृतमातुरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण। दृष्ट्वा तु देवि कुपितं भ्रुकुटीकराल मुद्यच्छशाङ्कसदृशच्छवियन्न सद्यः प्राणान्मुमोच महिषस्ततदीव चित्रं कैर्जिभ्यते हि कुपितान्तकदर्शनेन। देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेतन्नीतं बलं सुविपुलं महिषासुरस्य। तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्त एव निवृतात्मजभृत्यधारा येषां सदाभ्युदयदा भवति प्रसन्ना। धर्म्यानि देवि सकलानि सदैव कर्म नियत्या धृतः प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रयेऽपि फलदाननु देवि तेन। दुर्गे स्मृता हरसि भीतिमशेष जन्तो स्वस्थे स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि कात्वधन्या सर्वोपकारकरणाय सदार्धचित्ता। एभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं संग्राममृत्युमधिगम्य दिवं प्रयान्तो मत्वेति नूनमहितान् विनिहंसि देवी। दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरा नरिषु यत् प्रहिणोषि शस्त्रं लोकान् प्रयान्तु रिपवोऽपि शस्त्रभूता एतं मतिर्भवति ते स्वपितेति साध्वी। खड्गप्रभानिकरविषपूर्णैस्तथोग्रे शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नागतां विलयमंसुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत्। दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैव चिन्त्यमतुल्यमन्ये वीर्यं च ह्यन्त्रिहृतदेव पराक्रमाणां वैरेष्वपि प्रकटितैव दया त्वयेतम्। केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्ट्वा त्वय्येव देवि वरदे भुवनत्रयेऽपि। त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीता दिवं रिपुगणा भयमप्यपास्तम् अस्माकमस्मं मुनमदसुरारिभवं नमस्ते। शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन न पाहि चापज्याने स्वनेन च। प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी। सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि ते रक्षास्मां तथा भुवम्। खड्गशूलगदादीनि यानि चास्त्राणि त्र्यम्बके कर्पल्लवसङ्गिनी तैरस्मान् रक्ष सर्वथा। ऋषिर्वाच एवं स्तुता सुरैर्दिव्ये कुसुमैर्नन्दनोद्भवे अर्चिता जगतां धात्री तथा गन्धानुलेपने। भक्त्या समस्तैस्त्रिदिशैर्दशैर्दिव्यैर्धूपैस्तु धूपिता प्राहो प्रसाद सुमुखी समस्तान् प्रणतान् सुतान्। दैव्युवाच व्रीयतां त्रिदशा सर्वे यदस्मत्तो विवाञ्छितः। देवा ऊचुः भगवत्या कृतं सर्वं नो किञ्चद विशिष्यते यदयं निहतः शत्रुरस्माकं महिषासुरः। यदि चापि वरो देयस्यास्माकं महेश्वरे संस्मृता संस्मृता त्वं नो हिंसेथाः परमापदः। यश्च मर्त्यस्तवैरेभिस्त्वं स्तोष्यत्यमलानने तस्य वित्वर्धविभवैर्धनदारादिसम्पदां वृद्धये स्मत्प्रसन्ना त्वं भवेथाः सर्वदाम्बिके। ऋषिर्वाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवन्तर्हिता नृप। इत्येतत् कथितं भूप शम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी। पुनश्च गौरीदेहात् सा समुद्भूता यथा भवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयो। रक्षणाय च लोकानां देवानामुपकारिणी तच्छ्रीनिस्वमया ख्यातं यथावत् कथयामि ते। ह्रीं ॐ नमः चण्डिकायै। ॐ जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। ॐ सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। शरणागतदीनार्तो परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणी नमोऽस्तु ते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोऽस्तु ते। शानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। सरस्वती नमस्तुभ्यं वरदे कामरूपिणीम् अविद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसारपरमामाद्यां जगद्व्यापनीं अवीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां च दधतीं पद्मासने संस्थिताम् अवन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। सर्वेषां मङ्गलं भवतु। ओम।